अभिवादये, अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे। आदौ प्रमुखाः वार्ताः। वैश्विकार्थिक अनिश्चितता स्थितिक्रमे भारतेन पुनरेकवारं प्रदत्तः स्वप्रबलक्षमतायाः परिचयः। जनवरी मासतः मार्च मासं यावत् उत्कृष्टा अंकिता देशस्य सकलगृहोत्पादकता वृद्धिः। आशया द्विगुणितगत्या संवर्धिता भारतीय अर्थव्यवस्था। नेपालदेशस्य विदेशमन्त्रिणः शिशिर खनाल इत्येतस्य भारतयात्रा। अद्य विदेशमन्त्रिणं डॉक्टर एस जयशंकरम् इत्येतं सम्मिलेत् असौ। द्विपक्षस्तरीयसम्बन्धानां सुदृढीकरणरूपं लक्ष्यमाधृत्य भवेत् द्वयोः मध्ये चर्चा। भारत संयुक्त राज्य अमेरिका देशयोः वाणिज्यपरायाः सहमत्याः प्रथमचरणाय सम्मिलेत् अन्तिमरूपम्। केन्द्रीयोद्योगमन्त्री पीयूष गोयलः आशां प्रकटितवान्। जुलाई मासस्य मध्यकालं यावत् पूरितं भवेत् अस्मदीयलक्ष्यम्। संयुक्त राज्य अमेरिका देशेन चतुर्णाम् ईरानदेशीयानां ड्रोन यन्त्राणां विध्वंसनस्य विहितम् आख्यानम्। ईरानदेशस्य वक्तव्यं तावत् ओमान खात्यां संयुक्त राज्य अमेरिका देशस्य युद्धपोतेषु विहितः अस्माभिः अपि प्रहारः। अथ अन्तरष्टादशवर्षदेशीयस्य पुरुषवर्गस्य हॉकी क्रीडा तावत् प्रतियोगितायाम् अद्य जापानदेशं विरुध्य अन्तिमे निर्णायके च द्वन्द्वे विजयार्थं प्रयतमानं स्यात् भारतीयं दलम्। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी ह्यः गुजरातराज्यस्य स्वके प्रवासक्रमे अनेकसहस्रकोटिरूप्यकसमन्वितानां विविधपरियोजनानाम् आधारशिला संस्थापनं शुभारम्भं च विहितवान्। मार्ग विद्युदौद्योगिक विकासादि क्षेत्राणि आलक्ष्य एताः परियोजनाः इति अवधातव्यम्। प्रधानमन्त्रिणा तावत् नैराश्यं गतानां जनानां भत्सनां विधाय उक्तं यत् देशस्य आत्मनिर्भरतारूपं सङ्कल्पम् अभिलक्ष्य ये उपहासं कुर्वन्ति ते तादृशाः वा जनाः एव ये वर्षदशकानि यावत् आत्मनिर्भरतादिशि देशं न उन्नीतवन्तः इति। आज देश में कुछ निराशावादी लोग हैं जो आत्मनिर्भर भारत अभियान का मजाक उड़ाते रहते हैं। देश के इस संकल्प को वो लगातार नीचा ही दिखाते हैं। ये वो लोग हैं जिन्होंने हमेशा भारत को दूसरे देशों पर निर्भर रखा। वो लोग ये भूल जाते हैं कि दूसरों पर निर्भर देश विकास की वो ऊंचाई कभी प्राप्त नहीं कर सकता जिसका वो हकदार है। गुजरात प्रवासात् परं प्रधानमन्त्रिणा तावत् दमनक्षेत्रं सम्प्राप्य एतत् क्षेत्रार्थमपि अनेकविकासपरियोजनाः उपहृताः। येषु नमो इत्याख्ययुतौ विमानपत्तनचिकित्सालयौ मुख्यास्पदत्वं भजेते। ततः एव प्रधानमन्त्री तावत् लक्षद्वीपमालक्ष्य अपि जलपोताश्रयणादिविषयिणीः परियोजनाः उपायनीकृतवान्। त्रिपुरा राज्यस्य यात्रावधौ केन्द्रीय गृहमन्त्री अमित शाहः भारत बांग्लादेशयोः सीमासुरक्षायाः समीक्षां विहितवान्। गृहमन्त्री बीएसएफ अर्थात् सीमासुरक्षा बलम् इत्यस्य अधिकारिभिः अथ सैनिकैः समम् उपवेशनं विधाय सुरक्षाव्यवस्थाविषयिणीमपि चर्चां विहितवान्। गृहमन्त्रिणा प्रतिपादितं यत् सीमासुरक्षा राष्ट्रियसुरक्षायै महत्त्वपूर्णाधारस्वरूपा अस्ति इति। वैश्विकार्थिकता तावत् निश्चितता स्थितिक्रमे भारतेन पुनरेकवारं स्वप्रबलक्षमतायाः परिचयः प्रदत्तः अस्ति। वस्तुतः जनवरी मासतः मार्च मासं यावत् उत्कृष्टा तावत् सकलगृहोत्पादकता वृद्धिः अंकिता जाता अस्ति। द्विगुणितगत्या भारतीय अर्थव्यवस्था एतन्मध्ये संवर्धिता अस्ति।
रिजर्व बैंक ऑफ इंडिया इत्येतस्य भारतीयाधिकोषस्य मौद्रिकनीतिसमितेः स्वीयद्विमासिकसमीक्षायां निक्षेपमितिं पूर्ववदेव संस्थापितवती। मुम्बईनगरे 3 दिनानि यावत् प्रचलितायाः मौद्रिकनीतिसमित्याः तावत् उपवेशनस्य अनन्तरं RBI इत्येतस्य हि शासनाध्यक्षः संजय मल्होत्रा इत्यसौ एतेषां निर्णयानां घोषणां विहितवान्। समित्या वस्तुतः सर्वसम्मत्या निक्षेपमित्यां न कथमपि परिवर्तनं विधाय यथावदेव तस्याः पुनरपि ख्यापनं विहितम्। नेपालदेशस्य विदेशमन्त्रिणा शिशिर खनाल इत्येतस्य 3 दिवसीया भारतयात्रा प्रवर्तमाना अस्ति। अद्य असौ डॉक्टर एस जयशंकर इत्येतं सम्मिलेत् अथ द्विपक्षस्तरीयसम्बन्धानां सुदृढीकरणरूपं लक्ष्यमाधृत्य तावत् विशेषतः चर्चाम् अपि कुर्यात्। भारतीय जनता पार्टी इत्येतेन दलेन राज्यसभायाः ऐषमः द्विवार्षिकनिर्वाचनार्थम् अथ ओडिशाराज्ये राज्यसभायाः भविष्यमाणाय उपनिर्वाचनाय प्रत्याशिनां नामानि समुद्घोष्टानि। भाजपा इत्येतस्य दलस्य केन्द्रीयनिर्वाचनसमितेः अरुणाचलप्रदेश, गुजरात, मध्यप्रदेश, मणिपुर, राजस्थानराज्येभ्यः राज्यसभानिर्वाचनाय प्रत्याशिनां नामसु स्वानुमतिं दृढीकृतवती। अरुणाचलप्रदेशात् ताई तागाक इत्यसौ, गुजरातराज्यात् राजूभाई शुक्ल, मुकेशभाई राठवा, मानसिंह परमार, जितेन्द्र मेघजीभाई कंचारिया इत्येते प्रत्याशित्वेन समुद्घुष्टाः अभवन्। मध्यप्रदेशात् तावत् भाजपा इत्येतस्य दलस्य महासचिवः तरुण चुग इत्यसौ अथ रजनीशाग्रवालः च प्रत्याशित्वेन स्तः। अपरत्र दलेन एतेन मणिपुरराज्यात् ए शारदादेवी इत्यसौ प्रत्याशित्वेन समुद्घुष्टा। तावत् भाजपा इत्येतद्दलं राजस्थानराज्यात् डॉक्टर अलका गुर्जर इत्येताम् अथ डॉक्टर सतीश पुनिया इत्येतं च निर्वाचनप्राङ्गणे आनीतवत्। तत्रैव ओडिशाराज्ये राज्यसभां निध्याय उपनिर्वाचनाय देवाशीष सामन्तराय इत्यसौ भाजपादलस्य प्रत्याशी समुद्घुष्टः अस्ति। दिवसेषु एतेषु सामाजिकान्तर्जालपटलेषु वृत्तमेतत् व्यापकतया प्रसृतमस्ति यत् रिजर्व बैंक ऑफ इंडिया इत्येतया संस्थया प्रायः $12 सम्मितमूल्यान्विता सुवर्णसम्पत् विक्रीता इति। परन्तु PIB फैक्ट चेक इत्येतद्वारा एतस्य वृत्तस्य सम्पूर्णतः मिथ्यात्वं संसाध्य दर्शितमस्ति। RBI इत्येतस्याः संस्थायाः दत्तांशानुसारेण भारतस्य विदेशमुद्राभण्डारे सुवर्णस्य अंशः गतवर्षस्य सेप्टेम्बर् मासस्य अपेक्षया समृद्धः जातः अस्ति। एवं RBI इत्येतस्याः संस्थायाः स्वके मासिके प्रतिवेदननिरूपके विवरणे अपि निरूपितं जातमस्ति। एतस्य नवीनतमसंस्करणसमन्वितं विवरणं RBI इत्येतस्याः आधिकारिकजालपुटे अपि उपलब्धमस्ति इति अवधातव्यतथ्यम्। हिमाद्रौ तरुणाः सर्वे संस्कृतध्वजवाहकाः ज्ञानदीपं नयामोद्य भारतस्य नवोदितम् इत्येतम् उद्घोषमाश्रित्य अनतिचिरमेव केन्द्रीयसंस्कृतविश्वविद्यालयस्य 51 सदस्यीयं छात्रमार्गदर्शकसमन्वितं दलं हिमाचलप्रदेशस्य कुल्लूमण्डले 12,000 फीट् समुन्नतं रोलोखोलीस्थानं प्रति साहसिकपर्वतारोहणाभियानं सफलतया सम्पाद्य पुनरावर्तितवत्। वस्तुतः हिमालयस्य शिखरे शिखरे संस्कृतं, भारतस्य गेहे गेहे संस्कृतम् इत्येतद् लक्ष्यम् अङ्गीकृत्य संस्कृतेन सह पर्वतारोहणाभियानपरः कार्यक्रमः एषः केन्द्रीयसंस्कृतविश्वविद्यालयस्य तरुणोदयसंस्कृतसेवासंस्थायाः संस्कृतभारत्याः च संयुक्ततत्त्वावधाने आयोजितः आसीत्, यत्र छात्राणां महीयानुत्साहः अपि दृष्टिङ्गतः। क्षणं तिष्ठ तिष्ठ पश्यन्तु अत्र एतद् दृश्यं बाइकल गया अस्मिन् दृश्याहं पल्पलायमानम् वन्दे मातरम् वन्दे मातरम् जय संस्कृतम् जय भारत। केन्द्रीय संस्कृत विश्वविद्यालयस्य छात्रकल्याणाधिष्ठात्री प्रोफेसर लीना सक्करवालवर्या तावद् अभियानमेतत् आलक्ष्य एतस्य उद्देश्यादिविषये निरूपितवती। हिमालयात् भारतस्य गृहे गृहे संस्कृतं भवेत्, संस्कृतभाषायाः वाणी सर्वत्र गुञ्जायमाना स्यात्, संस्कृतभाषायाः प्रचारः सर्वत्र स्यात्, एकभारतं श्रेष्ठभारतं च भवेत् इदमुद्दिश्य अस्य कुल्लूमण्डलस्य हिमालयपर्वतारोहणस्य कार्यक्रमः केन्द्रीयसंस्कृतविश्वविद्यालयस्य तरुणोदय संस्कृत संस्थायाः संयुक्ततत्त्वाधाने आयोजनं कृतम्।
अस्य कार्यक्रमस्य उद्देश्यमिदं वर्तते यत् संस्कृतस्य छात्राः सर्वत्र अवसरान् प्राप्नुयुः, संस्कृतस्य प्रचारः सर्वत्र भवेत्, संस्कृतभाषा न केवलं भारते अपि तु सम्पूर्ण संसारे गुञ्जायमाना भवेत्। तरुणोदय संस्कृत सेवा संस्थायाः ए विजयेन्द्र राववर्यः प्रतिपादितवान् यत् एतादृशैः अभियानैः नेतृत्वक्षमता, आत्मविश्वासः, साहसम्, अनुशासनं, पर्यावरणजागरूकता इत्येतं सर्वं समेत्य संस्कृतप्रसारः इतोपि सम्भाव्यते इति। गतवर्षत्रयतः केन्द्रीय संस्कृत विश्वविद्यालयतः अपि एषा योजना स्वीकृतम् अस्ति। अस्मिन् वर्षे रोलिकोली मध्ये षष्ठमवर्षस्य संस्कृतध्वजारोहणकार्यक्रमम् अभवत्। एतस्य ध्वजारोहणसन्दर्भे समग्रदेशे 50 संस्कृतछात्राः भागं स्वीकृतवन्तः। बहु उत्तममासीत्। केन्द्रीयसंस्कृतविश्वविद्यालयस्य कुलपतिमहोदय सर्वदा वदन् अस्ति, संस्कृतः छात्रः इत्युक्ते नासिकं गृहीत्वा न उपविशन्ति, ते सर्वत्र सर्वदा भवति, साहसमपि कुर्वन्ति इति दर्शयितुम् एतादृश चारणव्यवस्थां गतवर्षत्रयतः कुर्वन्तः सन्ति। अग्रेपि सः उक्तवान् अस्ति, अग्रे स्वर्गारोहणपर्यन्तं वयं गच्छामः, अहमपि आगच्छामि इति एषः उक्तवान् अस्ति। संस्कृतप्रचारं प्रसारार्थम् एतादृश कार्यक्रमः आवश्यकमिति तस्य मनसि अस्ति। अतः वयमपि शिवमोग्गतः साहाय्यं कुर्वन्तः स्मः। प्रियाः वार्तावली समीक्षकाः, भवन्तः संस्कृतिसंवलितस्य वार्तावली इत्याख्यस्य कार्यक्रमस्य प्रसारणम् अद्य सायं 7:30 अवलोकयितुं शक्नुवन्ति। एतस्यैव कार्यक्रमस्य पुनः प्रसारणं श्वः अर्थात् रविवासरे प्रातः 7:00 भवति इत्यपि स्मारयितुं दर्शयामः वयम् एतत् सद्यस्तनं प्रचारचलच्चित्रम् एतत्। स वै पण्डित उच्यते। भारतस्य सांस्कृतिकसम्पत्तेः संरक्षणार्थं प्रशासनम् अस्ति सततं प्रयतमानम्। प्रसन्नता स्यात् मनसि, प्रसन्नतया विना न किञ्चिदपि सिद्ध्यति। तस्मात् अन्तरङ्गेण समाहितेन काव्यम् अवधानिना एवम् अवधानिने एतानि सर्वाणि अपि प्रयोजनकराणि भवन्ति। नमैदं श्रीदक्षिणामूर्तये। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।